वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां सर्वेभ्यः स्वागतं व्याहरामः। मम नाम जय रामकृष्णः इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरण विभागे आचार्योऽस्मि। अद्य लघुशब्देन्दुशेखरम् आश्रित्य दशमं पत्रं स्त्री प्रत्यय प्रकरण अविभाव संबंध प्रकरण संबद्धं पत्रं भवति। तत्र आदौ पाठस्य मुख्यांशाः भवन्ति। उपोद्घातः आदौ स्त्री प्रत्यय प्रकरणम् आरभ्यते इति हेतोः तत्प्रकरण संबद्धः उपोद्घातः। स्त्रियाम् इति सूत्रस्य लघु व्याख्यानं लौकिक लिंग लक्षणाश्रये खट्वादौ अव्याप्ति प्रदर्शनम मृगतृष्णा गंधर्व नगरादि दृष्टान्ताभ्याम अव्याप्ति वारणम भाष्य प्रामाण्येन लिंग व्यवस्था सत्वादि गुणानाम उपचयादिना लिंग बोधः पाठस्य सारः इत्येते अस्य पाठस्य मुख्याः अंशाः भवन्ति। उपोद्घातरूपेण किंचिदादौ उच्यते। भगवता पाणिनिना प्रणीतानां वृद्धिरादैच् इत्यादीनां सूत्राणां सर्वेषामपि भट्टोजीदीक्षित महाशयेन सिद्धान्तकौमुदी नाम्ना व्याख्या काचन प्रणीता। अत्र सिद्धान्तकौमुद्याः प्राशस्त्यं कियद्वर्तते इत्युक्ते कौमुदी यदि कंठस्था वृथा भाष्ये परिश्रमः कौमुदी यज्जगण्ठस्था वृथा भाष्ये परिश्रमः इति। अनेन श्लोकेन किं ज्ञायते इत्युक्ते महाभाष्ये ये सिद्धान्ताः सन्ति ते सर्वेपि सिद्धान्तकौमुद्यां संस्थापिताः सन्ति। अतः कौमुद्यां सुष्ठुज्ञानं भवति चेत् महाभाष्ये परिश्रमः एव कर्तव्यः न भवति। अनायासेन महाभाष्यस्थाः सिद्धान्ताः ज्ञायन्ते इति। एवं कौमुदी यदि अकण्ठस्था नाम कौमुद्याः ज्ञानं नास्ति चेत् वृथा भाष्ये परिश्रमः इत्युक्ते भाष्ये कोऽपि अंशः सुष्ठु न ज्ञायते। अनया रीत्या सिद्धान्तकौमुद्याः प्राशस्त्यम् आश्रित्य अयं श्लोकः कश्चन वरीवर्ति। दीक्षितमहाशयः सिद्धान्तकौमुद्याः स्वयमेव प्रौढमनोरमा इति व्याख्यानं प्रणीतवान्। एवं नागेशोपाध्यायेन लघुशब्देन्दुशेखर इति नाम्ना व्याख्या रचिता। अयं नागेशोपाध्यायः न केवलं लघुशब्देन्दुशेखरस्य कर्ता किन्तु वैयाकरण सिद्धांत लघुमंजूषा परिभाषेन्दुशेखरः इत्येवमादीनां ग्रन्थानां प्रणेता अस्ति श्रीमान् नागेशोपाध्यायः। सम्प्रति स्त्री प्रत्यय प्रकरणम् अविभाव प्रकरणम् आश्रित्य इदं पत्रं प्रवर्तते इत्युक्तं। तत्र आदौ स्त्री प्रत्यय प्रकरण संबद्धतया किञ्चिदेव विचारः करिष्यते। स्त्रियाम् इति सूत्रम् आदौ अस्य सूत्रस्य लघु व्याख्यानं किञ्चिदेव क्रियते। अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमे पादे तृतीयं सूत्रं न्याप्रातिपदिकात् इति। अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमपादे तृतीयं सूत्रं भवति स्त्रियाम् इति। अत्र न्याप्रातिपदिकात् इति सूत्रम् अधिक्रियते। इदञ्च सूत्रं नाम स्त्रियाम् इति सूत्रं समर्थानां प्रथमाद्वा इति यावत् अधिक्रियते। अधिकारो नाम कः इति चेत् स्वस्थले वाक्यार्थबोध अजनने सति स्वानन्तरवर्ति विध्युपकारित्वम् अधिकारत्वम् इति। नाम अधिकारसूत्रं यत्र पठ्यते यत्र उपदिश्यते तस्मिन् स्थले तत्सूत्रार्थबोधः न ज्ञायते किन्तु तदनन्तरवर्तीनि यानि सूत्राणि सन्ति तत्र अस्य सूत्रस्य विनियोगः भवति अस्य सूत्रस्य उपकारकत्वं भवति इति हेतोः स्वस्थले वाक्यार्थबोध अजनने सति स्वानन्तरवर्ति विध्युपकारकत्वम् अधिकारत्वम् इति। अनया रीत्या स्त्रियाम् इत्यधिकारसूत्रम् इति। एवं स्थिते
अत्र ज्ञाप्रातिपदिकात् इत्यधिक्रियते इत्युक्तं। किन्तु ज्ञाप्रातिपदिकात् इत्यत्र अंशद्वयं, ज्ञापिति एकः अंशः, प्रातिपदिकादित्यपरः अंशः। अत्र प्रातिपदिकात् इत्येव सम्बध्यते, ज्ञाप् इत्यंशः न सम्बध्यते। कुतः इत्युक्ते ज्ञाप् इति शब्देन ङी आप् द्वयोर्ग्रहणं, तत्र पुनः ङी इति शब्देन ङीपु ङीषु ङीन् त्रयाणां ग्रहणम्, आप् इति शब्देन टापो डापो चाप् त्रयाणां ग्रहणम्। अतः ङीप् ङीषु ङीन् एवं टापो डापो चाप् इत्येते प्रत्ययाः, नाम ञन्तः यः प्रत्ययः एवं आवन्तः यः प्रत्ययः तावपि अत्रैव विधीयेते इति हेतोः अत्र ज्ञाप् इत्यंशः न सम्बध्यते, किन्तु केवलं प्रातिपदिकादित्येव सम्बध्यते। तथा च अयमर्थः भवति प्रातिपदिकात् स्त्रियां वक्ष्यमाणाः प्रत्ययाः प्रवर्तन्ते इति। आदौ स्त्रियाम् इत्युच्यते, किं स्त्रीत्वं नाम इति शङ्का विहिता भाष्ये। यतोहि सूत्रं कथमत्र वर्तते, स्त्रियाम् इति। स्त्रियां नाम वक्ष्यमाणाः प्रत्ययाः स्त्रीलिङ्गे प्रवर्तन्ते इति सूत्रार्थः उक्तः। सत्यम्, आदौ किं नाम स्त्रीत्वमिति ज्ञायते चेत् तदानीं वक्ष्यमाणाः प्रत्ययाः स्त्रीत्वरूपे अर्थे भवन्ति इति वक्तुं शक्यते। इति चेत् तदेव तत्र शङ्कितुः आशयः, स्त्रियाः अपरिभाषितत्वात्, नाम स्त्रीत्वं नाम किम् इति व्याकरणशास्त्रे नोक्तम् इति हेतोः इयं शङ्का याति। भवतु भोः, स्त्रीत्वं नाम किं, लौकिकं स्त्रीत्वमिति वर्तते, तस्य ग्रहणं स्वीकुर्मः इति चेत् नाम लौकिकं लिङ्गम् इति किञ्चित् वर्तते। यथा स्तनकेशवती स्त्री स्यात् लोमशः पुरुषः स्मृतः उभयोरन्तरं यच्च तदभावे नपुंसकम् इति। यत्र स्तनौ केशाश्च यस्यां भवन्ति सा स्त्री इति, यस्मिन् लोमानि भवन्ति सः पुरुषः इति। इदमुभयं यत्र नास्ति, उभयोरन्तरं, नाम उभयोः अत्र अन्तरशब्दः सादृश्यपरः, नाम स्त्रीत्वसादृश्यम् एवं पुरुषत्वसादृश्य एतद् उभयं यत्र वर्तते अथवा उभयं यत्र नास्ति तद्भावे नपुंसकम् इत्येवं रीत्या लौकिकं लक्षणमुक्तं लिङ्गलक्षणं। तत्र किं नाम स्त्रीत्वम् इत्युक्ते स्तनकेशवती स्त्री स्यात् इति स्पष्टमुक्तेव लोके। अतः तदेव अत्राप्याश्रियते स्त्रियामिति सूत्रे, अतः कोऽपि क्लेशः नास्ति। अतः स्त्रियामित्युच्यते किं स्त्रीत्वं नाम इति प्रश्नस्य आवश्यकता नास्ति, यतोहि लौकिकं यत् लिङ्गलक्षणं तदत्र आश्रयितुं शक्यते इति चेत् न शक्यते। कुतः इत्युक्ते अत्र शङ्का क्रियते, अग्रे एतद्विषये बहु वक्तव्यमस्ति, तथापि सम्प्रति किञ्चिदेव तत्र प्रस्तूयते। भवद्भिः किमुक्तं, लौकिकं लिङ्गं समाश्रियते इति। आदौ स्त्री नाम किम् इति चेत् स्तनकेशवती स्त्री स्यात्। सत्यं, रमा गौरी लक्ष्मी लता भामा पद्मा इत्यादौ एतल्लक्षणं वर्तते, स्तनकेशवत्वरूपलक्षणं वर्तते। किन्तु आकारान्त स्त्रीलिङ्गः खट्वा शब्दः इति। खट्वा इति स्त्रीलिङ्गत्वेन लोके प्रयोगः क्रियते, किन्तु तत्र खट्वायां, खट्वा नाम मञ्चः, तत्र स्तनकेशवती इति यल्लक्षणमुक्तं तत्त्वं तत्र नास्ति किल, अतः अव्याप्तिः इति। एवमेव पुंलक्षणं किम् इत्युक्ते लोमशः पुरुषः स्मृतः इति। यथा देवदत्तः यज्ञदत्तः मैत्रः चैत्रः इत्यादिषु लोमशत्वं प्रतीयते, किन्तु अकारान्तः पुंलिङ्गः वृक्षशब्दः इति वृक्षशब्दस्य पुंलिङ्गत्वम् उक्तम्। इदं पुंस्त्वं यथा देवदत्तादौ विद्यमानं लोमशत्वरूपं लक्षणं वर्तते, तद् अत्र वृक्षे नास्ति किल इति हेतोः लौकिकस्य लिङ्गस्य समाश्रयणे खट्वादौ आदिशब्देन वृक्षे, नाम खट्वायां स्त्रीत्वलक्षणं नास्ति, वृक्षे पुरुषत्वलक्षणं नास्ति इति हेतुः अव्याप्तिः
एतत् सर्वं मनसि निधाय प्रश्नः कृतः भाष्ये स्त्रियाम् इत्युच्यते किं स्त्रीत्वं नाम इति। लौकिकं लिङ्गलक्षणं पूर्वमुक्तं स्तनकेशवती स्त्रीश्च लोमशः पुरुषः स्मृतः इत्येवम्। इदानीं तत् कारिकासम्बद्धतया किञ्चित् विचारः क्रियते। स्तनौ च केशाश्च स्तनकेशाः द्वन्द्वसमासः। ततः मतु प्रत्यय नाम स्तनकेशाः अस्यां सन्ति इत्यस्मिन् अर्थे स्तनकेश इत्यस्मात् प्रातिपदिकात् तदस्याश्चस्मिन् इति मतु इति सूत्रेण मतु प्रत्ययः। मतु प्रत्यये उकार पकारे रणबन्धलोपः। मादुबुधायाश्च मतोर्वयवादिभ्यः इति सूत्रेण मकारस्य स्थाने वकारादेशः। तथा च स्तनवत् इति जातम्। इदानीं मतुप् इत्यत्र उकारस्य इत्संज्ञा। एतावता उगित् अयं प्रत्ययः भवति इति हेतोः उगितश्च इति सूत्रेण ङि प्रत्यये सति स्तनकेशवत् ङि नकार पकार णबन्धलोपे स्तनकेशवत् इ स्तनकेशवती इति। कोऽर्थः? यस्यां स्त्रियां स्तनौ केशाश्च भवन्ति सा स्तनकेशवती इति। एवं लोमशः पुरुषः स्मृतः इत्युक्तम्। लोमन् इति नान्तं प्रातिपदिकं तस्मात् मत्वर्थे नाम लोमानि अस्य सन्ति इत्यस्मिन् अर्थे लोमादि पामादि पिच्छादिभ्यः शने लचः इति सूत्रं। तेन सूत्रेण श इति प्रत्ययः विधीयते। नाम लोमन् श न लोपे सति लोमशः इति। अत्र प्रश्नः भवति श इति प्रत्ययः अस्ति किल, यथा रामान् इत्यत्र शस् प्रत्यये सति द्वितीय बहुवचने लशक्वतद्धित इति सूत्रेण शकारस्य इत्संज्ञालोपस्य कृतः तद्रीत्या लोमादिपामादिपिच्छादिभ्यः शनेन च इति सूत्रेण विहितस्य श इति प्रत्ययस्य इत्संज्ञा कुतो नास्ति इति चेत् भोः येन सूत्रेण भवता इति संज्ञा उच्यते तदेव सूत्रं किञ्चित् पश्यतु पुनरेकवारं। लशक्वतद्धिते अतद्धिते इत्युक्तम्। अतः अयं तु तद्धित प्रत्ययः श इति। अतः अतद्धिते इति निषेधात् शकारस्य इत्संज्ञा न प्रवर्तते इति। एवं स्थिते पुनः प्रश्नः अस्ति स्तनौ केशाश्च इत्युक्ते पुरुषाणामपि सूक्ष्मरूपतया स्तनौ भवतः पुरुषाणामपि केशाः भवन्ति। तर्हि इदं लक्षणं नाम स्तनकेशवती स्त्रीस्य लक्षणं यद्वर्तते तत् पुरुषेऽपि स्यात् इति अधिव्याप्तिः इति चेत् भोः अत्र यः मतु प्रत्ययः उक्तः एवं यः श इति प्रत्ययः उक्तः अत्र उभयत्रापि अतिशायने अर्थे मतु अतिशयिते अर्थे श प्रत्ययः। कथम् इत्युक्ते भूमनिन्दा प्रशंसासु नित्ययोगे तिशायने संबंधे स्थिविवक्षायां भवन्ति मधुबादयः इति। नाम भूमा बहुत्वं निंदा प्रशंसा नित्ययोगे अतिशायने एवं संबंधे च अर्थे अस्थिविवक्षायां मधुबादयः भवन्ति इत्यर्थः। प्रकृते कुत्र स्तनकेशवती इत्यत्र यः मतु प्रत्ययः एवं लोमशः इत्यत्र यः श इति प्रत्ययः अत्र अतिशायने अर्थे प्रवर्तेते इमो द्वौ प्रतिविधहेतोः। नाम अतिशयितौ स्तनौ अतिशयिताः केशाः यस्यां सन्ति सा स्त्री इति। एवं अतिशयितानि लोमानि इति एवं रीत्या अर्थः पुरुषः भवति इति। उभयोरपि स्त्रीपुंसयोः अन्तरं नाम सदृशं सादृश्यं नाम स्तनलोमाद्युभयो व्यञ्जनं नाम नपुंसक स्वभावः कः इत्युक्ते तत्र स्तनयोरपि व्यङ्ग्यता लोम्नामपि व्यङ्ग्यता प्रतीयते इति हेतोः उभयोरपि स्त्रीपुंसयोः सादृश्यं यत्र वर्तते तत् नपुंसकम् इत्येवं रीत्या लक्षणमुक्तम्। एवं स्थिते अव्ययेषु तिङन्तेषु च तदभावात् इदानीं प्रश्नः भवति कः इत्युक्ते स्तनकेशवती स्त्रीशा लोमशः पुरुषः स्मृतः तदभावे इत्येवं रीत्या उक्तं। तदभावे इत्युक्ते इदानीं तिङन्तशब्दः अस्ति अव्ययं वर्तते तत्रापि तर्हि नपुंसकत्वं स्यात् नाम भवति
गच्छति तिङन्ति एतेषु नपुंसकत्वं स्यात् एवम् उच्चैः नीचैः इत्यादीन् अव्ययानि सन्ति तेषामपि नपुंसकत्वं स्यात् इति चेत् तत्र उच्यते उभयोरन्तसमसादृश्यं यत्र प्रतीयते इत्युक्ते नपुंसकाख्यः यः व्यक्तिविशेषः तत्र इदं दृश्यते न तु तिङन्तेषु वा अव्ययेषु वा इति तदभावे इत्येतान् मात्रोक्तौ तत्र उभयोरन्तरं यच्च इति अनुक्त्वा तदभावे नपुंसकम् इत्येतान् मात्रोक्तौ तिङन्ते अव्यये च एतल्लक्षणस्य अतिव्याप्तिः स्यात् इति दोषः तद्वारणार्थमुक्तं तदभावे नपुंसकम् इति एवं स्थिते लौकिकं लिङ्गं यद्याश्रीयते न कुत्र स्त्रियामिति सूत्रे तर्हि अतिव्याप्तिः इति कथम् इति चेत् लिंगा स्त्री पुंसयोर्ज्ञाने भ्रुकुंसे ता प्रसज्येता इति भाष्यं पुनरपि श्रूयताम् लिंगात् स्त्री पुंसयोर्ज्ञाने लिंगात् इत्युक्ते लौकिकलिंगात् नाम लौकिके लौकिकं यद् लक्षणमुक्तं तदाश्रयेण स्त्री पुंसयोर्ज्ञाने भ्रकुंसे ता प्रसज्येत कोसौ भ्रकुंसो नाम इति चेत् अमरकोशकारः वदति भ्रकुंसश्च भृगुंसश्च भ्रूगुंसश्चेतिनर्थकः स्त्रीवेषधारी पुरुषः नाट्योक्तौ गणिकाजुगे तदनन्तरं तिष्ठतु नाम स्त्रीवेषधारी यः पुरुषः भवति नाम वस्तुतः सः पुरुषः एव तस्य नाम किं चैत्रः अथवा मैत्रः इत्यादि किन्तु यदि सः कदाचित् नाटकादिषु स्त्रीवेषं धारयति चेत् तस्य पुरुषस्य नाम स्त्रीवेषधारिणः पुरुषस्य भ्रकुंसः इति भ्रुकुंसः इति भ्रूकुंसः इति च नाम इति इदानीं प्रश्नः कः इत्युक्ते स्त्रीवेषधारणं यदा भवति तर्हि पुरुषस्यापि स्तनकेशादि सम्बन्धः तत्र प्रतीयते नाम तद्रीत्या अलङ्करणं क्रियते तर्हि स्तनकेशसम्बन्धः अस्मिन् भ्रकुंसे अथवा भ्रुकुंसे अथवा भ्रूकुंसेऽप्यस्ति इति हेतोः अत्रापि स्त्रीत्वं स्यात् तथा च भ्रकुंसशब्दात् भ्रुकुंसशब्दात् भ्रूकुंसशब्दात् वा टा प्रत्ययः स्यात् अजाद्य दष्टाप् अदन्तत्वात् टाप् स्यात् कुतः इत्युक्ते स्त्रीलक्षणानि यत्र सन्ति इति हेतोः कथं स्त्रीलक्षणानि इत्युक्ते अलङ्करणेन स्त्रीलक्षणानि अत्र सन्ति कथं भोः अस्माभिः नित्ययोगे मतुप्रत्ययः भवति इति पूर्वमुक्तं किल इति चेत् नित्ययोगे मतुप्रत्ययः इत्युक्तम् अतः इयं शङ्का नास्ति इति वक्तुं न शक्यते कुतः इत्युक्ते सामाजिकाः ये पुरुषाः भवन्ति नाम ये च तत्र नाटकं द्रष्टुं समायाताः सामाजिकाः ते किं पश्यन्ति अत्र स्त्रीवेषधारी तावदेव नाम स्त्रीत्वेनैव तेषां तत्र प्रतीतिर्भवति अयं तु पुरुषः वर्तते किन्तु स्त्रीवेषं धृतवान् इति बोधस्तु तेषां न भवति अतः सामाजिकानां स्त्रीवेषधारिणः तत्र दर्शनात् अवश्यं तत्र स्त्रीत्वलक्षणं स्यात् तथा च टाबादिकं प्रसज्येत किञ्च तथा स्वीकारे भवद्भिः किमुक्तं नित्ययोगे अतिशायने मतुपो इत्युक्तं किल तर्हि केशवपने स्त्रियाः स्त्रीत्वानापत्तिः काचन स्त्री भवति केनचित् कारणेन तत्र केशानां वपनं जातं यथा तिरुमलक्षेत्रम् आयान्ति चेत् भगवतः वेङ्कटेश्वरस्य सन्निधौ बह्व्यः स्त्रियः केशवपनं कारयन्ति इदानीं प्रश्नः भवद्भिः किमुक्तम् अतिशयिते अर्थे अथवा नित्ययोगे अर्थे मतुपि इत्युक्तं नित्ययोगः इत्युक्ते केशानां वपनं जातं तर्हि तत्र केशवत्वं नास्ति तर्हि स्त्रीत्वं न स्यात् इत्येवं रीत्या अव्याप्तिः भ्रकुंसकादौ अतिव्याप्तिः एवं यस्याः स्त्रियाः केशानां वपनं जातं तत्र स्त्रीत्वलक्षणं न स्यादिति अनापत्तिरिति अव्याप्तिः अतः इदं लौकिकं लिङ्गलक्षणम् आश्रयितुं न शक्यते इत्येवं रीत्या आक्षेपः कृतः किञ्च
लौकिकलिङ्गाश्रयणे अतिव्याप्तिः पुनरपि प्रदर्श्यते। नत्वं भाष्ये इदं वाक्यं नत्वं खरकुटीः पश्य खरकुट्यां लोमानि सन्ति इति। नाम खरकुटी इत्युक्ते नापितस्य यद्गृहं भवति तत् खरकुटी इति नाम। इदानीं खरकुट्यां नाम नापितस्य गृहे सर्वदा लोमानि भवन्ति इति हेतोः वस्तुतः खरकुटी इति शब्दः ईकारान्त स्त्रीलिङ्गः। इदानीं लोमशः पुरुषः स्मृतः इत्युक्ते तस्मिन् गृहे लोम्नाम् अतिशयितत्वं वर्तते इति हेतोः तत्रापि खरकुटी इति शब्दोऽपि पुंसि प्रयुज्येत। तथा च हरीन् इतिवत् रामान् इतिवत् अत्रापि तस्माच्चसो नः पुंसि इति सूत्रेण चसः सकारस्य नकारादेशे कृते खरकुटीन् पश्य इत्येवं रीत्या अनभीष्टं रूपं स्यात् इत्याशेन नत्वं खरकुटीः पश्य खरकुट्यां लोमानि सन्ति इति हेतोः। नाम तदेव विवरणं दीयते लोमशः पुरुषः स्मृतः इति अस्य शब्दस्य पुंस्त्वे द्वितीया बहुवचने नत्वापत्तिः नाम तस्माच्चसो नः पुंसि इति सूत्रेण नकारादेशः स्यात् इत्येकः दोषः। नाम नत्वं खरकुटीः पश्य इति। किञ्च द्वितीयः दोषः खट्वा वृक्षौ न सिद्ध्यतः इति। पूर्वमुक्तम् आकारान्त स्त्रीलिङ्गः खट्वा इति शब्दः। इदानीं तत्र खट्वायां स्तनकेशवतीत्वम् इति लक्षणं स्त्रियः तत्तु नास्ति। तर्हि स्त्रीलिङ्गत्वं नास्ति, किन्तु लोके कथं वर्तते आकारान्त स्त्रीलिङ्गः खट्वा शब्दः इति वर्तते इति हेतोः अस्य लक्षणस्य अत्र अव्याप्तिः। एवम् अकारान्तः पुंलिङ्गः वृक्षशब्दः इति। यथा चैत्रमैत्रदेवदत्तादौ लोमानि भवन्ति तद्रीत्या वृक्षे लोमानि न सन्ति इति हेतोः अकारान्तः पुंलिङ्गः वृक्षशब्दः इति वक्तुं न शक्यते। अनया रीत्या खट्वा वृक्षौ न सिद्ध्यतः नाम खट्वा शब्दस्य स्त्रीलिङ्गत्वं न स्यात् वृक्षशब्दस्य पुंलिङ्गत्वं न स्यात् कदा लौकिकस्य लिङ्गस्य आश्रयणे। खट्वायां स्तनादेः अभावात् वृक्षां लोम्नाञ्च अभावात् क्रमेण स्त्रीत्वं न स्यात् पुंस्त्वं न स्यात्। तर्हि किं स्यात् तदभावे नपुंसकम् इति लक्षणानुसारेण आकारान्त नपुंसकलिङ्गः खट्वा शब्दः अकारान्त नपुंसकलिङ्गः वृक्षशब्दः इत्येवं रीत्या वक्तव्यं स्यात्। तत् न इष्टं। लोके प्रसिद्धिर्वर्तते आकारान्त स्त्रीलिङ्गः खट्वा शब्दः इति अकारान्तः पुंलिङ्गः वृक्षशब्दः इति इदं तु न सिद्ध्येत् इत्येवं रीत्या खट्वा वृक्षौ न सिद्ध्यतः इति अव्याप्तिः अत्र प्रदर्शिता। तत्र समाधानमुच्यते भोः खट्वा वृक्षौ न सिद्ध्यतः इत्युक्तं किल। तत्र समाधानम् असत्तु मृगतृष्णावत् इति। मृगतृष्णा असत्यजलस्वरूपा भासते तद्वत् खट्वा वृक्षौ असता स्त्रीपुंसत्वेन भासेते इति। नाम मृगतृष्णा मरीचिका इति। नाम मृगतृष्णा इत्युक्ते जलं तत्र अस्तीव भाति किन्तु न भवति। अस्तीव भाति न भवति। असत्तु मृगतृष्णावत् मृगतृष्णा असत्यजलस्वरूपा भवति। मृगतृष्णायां जलं भवति तत्तु न सत्यम्। अतः मृगतृष्णायाः स्वरूपं कीदृशं भवति इत्युक्ते असत्यजलस्वरूपा जलं तत्र नैव भवति इति। तद्वत् खट्वा वृक्षौ असता स्त्रीपुंसत्वेन भासेते। नाम वस्तुतः तत्र किञ्चित् जाग्रते श्रूयतां मृगतृष्णायां वस्तुतः जलं नैव भवति किन्तु जलमस्ति इव भ्रान्तिर्भवति। तद्वत् खट्वायाम् एवं वृक्षे च यल्लक्षणमुक्तं तत्तु नास्त्येव किन्तु अस्ति इव भाति। असता स्त्रीपुंसत्वेन भासयते खट्वा वृक्षौ इति। अनेन किं ज्ञायते इत्युक्ते
बाह्यपदार्थानाम् असत्ता एव प्रतिपाद्यते. नाम बाह्ये यद्यद् लक्षणमुक्तं तद् बाह्ये दृश्यते वा न वा असतोऽपि तत्र लक्षणं भवति इति. नाम बौद्धस्थः पदार्थः इति. बौद्धः पदार्थः यथा स्वप्नभ्रमादिषु असन्तोऽपि पदार्थाः बाह्यपदार्थवत् अनुभूयन्ते. स्वप्ने वयं बहून् पदार्थान् पश्यामः ये वस्तुतः लोके कुत्रापि नैव उपलभ्यन्ते. यथा गगनकुसुमम् इत्यादि. एवं भ्रमः कदाचित् यथा रजतम् इति तस्य ज्ञानं जातम् एकस्मिन् वस्तुनि. तत्र वस्तुतः तत्तु रजतं न भवति, रङ्गमेव भवति. यथा रङ्गं दृष्ट्वा रजतम् इति भ्रमः, एवं स्वप्ने अविद्यमानस्यापि वस्तुनः तत्र दर्शनं तद्रीत्या असन्तोऽपि पदार्थाः बाह्यपदार्थवत् अनुभूयन्ते बुद्धौ. अतः पृथिव्यादि वस्तुजातं यद्यद् वर्तते तत्सर्वं बौद्धमेव इत्यवगन्तव्यं, न तु बहिष्ठं. नाम बाह्यः पदार्थः यः वर्तते स एव स्वीकार्यः इति नास्ति. बौद्धः पदार्थोऽपि स्वीकर्तुं शक्यः. तदेव परमार्थसारे उक्तं भगवता पतञ्जलिना, विप्रपृथ्व्यादिचित्तस्थं बहिष्ठं न कदाचन स्वप्नभ्रममदाद्येषु सर्वैरेवानुभूयते. मृगतृष्णायाम् उदकं शुक्तौ रजतं भुजङ्गमो रज्ज्वां तैमिरिकचन्द्रयुगवत् भ्रान्तमिदमखिलं जगद्रूपम्. कोऽर्थः? विप्र संबोधनं. पृथ्व्यादिचित्तस्थं बहिष्ठं न कदाचन. बाह्यपदार्थ एव सर्वदा स्वीकर्तव्यः इति नास्ति. कुतः? स्वप्नभ्रमप्रमदाद्येषु सर्वैरेव अनुभूयते. नाम बाह्यपदार्थ भिन्नोऽपि बौद्धः पदार्थः सर्वैरेव अनुभूयते स्वप्ने भ्रमे मदवशाच्च. कथमित्युक्ते अन्योऽपि दृष्टान्तः. मृगतृष्णायाम् उदकं पूर्वमुक्तं. मृगतृष्णायाः स्वरूपं किमित्युक्ते असत्यजलस्वरूपा इति. किन्तु तत्रापि जलमस्ति इव भाति. एवं शुक्तौ रजतं, नाम शुक्तिं दृष्ट्वा रजतत्वेन भ्रमः भवति. भुजङ्गमो रज्ज्वां, तदेव सर्परज्जु दृष्टान्तः इति. रज्ज्वां भुजङ्गमज्ञानं बौद्धः. वस्तुतः तत्र रज्जुरेव भवति, न तत्र भुजङ्गमः. शुक्तिरेव भवति, रजतं नास्ति. उदकं नास्ति, अथवा उदकम् अस्ति एव भाति. एवं तैमिरिकचन्द्रयुगवत् इति. नाम कदाचित् एक एव चन्द्रः जले वयं पश्यामः. यदा जलं किञ्चित् तत्र चलनम् अनुभवति तदानीं चन्द्रयुगवत्, नाम द्वौ चन्द्रौ स्तः इव भाति. अतः इदं सर्वं भ्रान्तम् अखिलं जगद्रूपम्. इदं सर्वम् असत्यमेव. किन्तु असत्यापि वस्तुनः सत्यत्वेन तत्र अस्माकं भ्रान्तिः वर्तते इति. एवम् अन्यदपि प्रमाणं तत्र उच्यते. गन्धर्वनगरं यथा. गन्धर्वनगरम् इति न कदाप्यन्तरिक्षे उपलब्धं. पूर्वमुक्तं यथा गगनकुसुमम् इति. गगनकुसुमम् इति कुत्रापि न भवति. आकाशपुष्पं कुत्रापि न भवति. तद्रीत्या गन्धर्वनगरे सः कश्चन गन्धर्वः आसीत्. गन्धर्वनगरमे तत्र अन्तरिक्षे न उपलभ्यते. अथापि गन्धर्वनगरव्यवहारः वर्तते. अतः असतामपि भावानां यथा अनुभवः अस्ति लोके, नाम गन्धर्वनगरे वा, नो चेत् स्वप्ने वा, भ्रमे वा, नो चेत् मरीचिका, तद्वत् खट्वादौ स्त्रीत्वादेर् वस्तुतः स्त्रीत्वं नास्ति, किन्तु असत्यस्त्रीत्वस्य तत्र भारम्. एव वृक्षे लौकिकं वस्तु नास्ति, किन्तु अविद्यमानस्यापि तस्य लक्षणस्य तत्र भ्रान्तिः इति. अत्र भर्तृहरिः वदति, यथा सलनिर्भासो मृगतृष्णासु जायते जलोपलब्ध्यनुगुणात् बीजात् बुद्धिर्जले असति. असत्यपि जले सलनिर्भासः मृगतृष्णासु यथा जायते. जलोपलब्ध्यनुगुणम्, जलम् उपलब्धमिव तस्य भ्रान्तिः वर्तते. अतः असत्यपि जले जलबुद्धिर्यथा जायते तद्वत् प्रकृतेऽपि इति. अतः
प्रतीतिमात्रेणैव शास्त्रकार्यनिर्वाहः इति। एवञ्च खट्वायां लौकिकं लिङ्गलक्षणं नास्ति, एवं वृक्षे लौकिकं लिङ्गलक्षणं नास्ति, अथापि अत्तथा भ्रान्तिं स्वीकृत्य आकारान्त स्त्रीलिङ्गः खट्वा शब्दः, अकारान्तः पुंलिङ्गः वृक्षशब्दः इत्येवं रीत्या व्यवहारः प्रचलति इत्येवं रीत्या तत्र समाधानम् उक्तम्। एवं स्थिते अन्योपि दृष्टान्तः अत्र दीयते, यथा आदित्यगतिः सती नोपलभ्यते तद्वत् खट्वा वृक्षयोः सल्लिङ्गं नोपलभ्यते इति। नाम आदित्यस्य गतिः वर्तते, कीदृशी गतिः इत्युक्ते यथा चैत्रः कश्चन गच्छति चेत् पद्भ्यां तस्य गमनं अस्माभिः साक्षात् द्रष्टुं शक्यते, किन्तु आकाशे सूर्यस्य गतिः अस्माकं प्रत्यक्षं नास्ति, किन्तु गतिः अस्ति इव अस्ति। तद्वत् खट्वा वृक्षयोः सल्लिङ्गं नोपलभ्यते, नाम विद्यमानोऽपि लिङ्गं तत्र नोपलभ्यते इति। आदित्यगतिः सती नाम प्रत्यक्षेण नोपलभ्यते, देशान्तरप्राप्त्या अनुमीयते, तथा खट्वा वृक्षयोः सदपि लिङ्गं सूक्ष्मत्वात् प्रत्यक्षेण ग्रहीतुम् अशक्यं। खट्वायां स्त्रीलिङ्गता वर्तते, वृक्षे पुंलिङ्गता वर्तते, सदपि लिङ्गं सूक्ष्मत्वात् प्रत्यक्षेण ग्रहीतुम् अशक्यं। तर्हि कथम् अयम् आकारान्त स्त्रीलिङ्गः खट्वा शब्दः इति, कथम् अकारान्तः पुल्लिङ्गः वृक्षशब्दः इति चेत् तत्कुर्तट्टाप् नादेशादि कार्यात् अनुमीयते। नाम खट्वा शब्दः आकारान्त स्त्रीलिङ्गः इति अस्माभिः अनुमीयते। कथम् अनुमीयते इत्युक्ते कार्यं दृष्ट्वा। किं तत् कार्यम् इत्युक्ते खट्वा खट्वे खट्वा नाम खट्वा इति टाप्, ततः यदा सुप्रत्ययः वितः हल्ङ्याभ्यो दीर्घः सुदुस्सप्रत्ययं हल् खट्वा इति। अनेन किं ज्ञायते, अत्र टाप् कृतः अतएव सुलोपो जातः, अतः यथा रमा भामा सीता पद्मा इत्याद्याः शब्दाः अयमपि तत्र आकारान्त स्त्रीलिङ्गशब्दः इत्यनुमीयते। एवं वृक्षान् इति वर्तते वृक्षशब्दस्य द्वितीया बहुवचने। अत्र वृक्षं वृक्षान् रामं रामौ रामान्, यथा रामं रामौ रामान् इत्यत्र तस्माच्च सोनः पुंसि इति सूत्रेण द्वितीया बहुवचनस्य शसः सकारस्य स्थाने नकारादेशे कृते रामान् इति यथा जातं, तद्वत् वृक्षान् इत्यत्रापि नकारादेशः प्रवृत्तः इति। अतः वृक्षान् इत्यत्र नादेशरूपं नकारादेशरूपं कार्यं दृष्ट्वा अयं पुंलिङ्गशब्दः इत्यनुमीयते। एवं खट्वा इत्यत्र टाप् प्रत्ययं दृष्ट्वा अयम् आकारान्त स्त्रीलिङ्गः खट्वा शब्दः इति अनुमीयते इति। तथा स्थूलं स्तनकेशादि क्वचित् भवति, तत्र स्त्रीत्वम् अस्ति एव, पूर्वमुक्तं। यथा स्थूलं स्तनकेशादि इत्युक्ते रमा भामा सीता लोके या या स्त्री वर्तते तत्र सर्वत्रापि स्थूलं स्तनकेशादि क्वचित् भवति इति हेतोः तत्र वास्तवं स्त्रीत्वम् अस्ति एव। यत्र च स्थूलं नोपलभ्यते तत्रापि अस्ति एव, यथा असत्तुमृगतृष्णावतु इति पूर्वं दृष्टान्तः उक्तः। एतावता असत्तुमृगतृष्णावति इत्येकः दृष्टान्तः, आदित्यगति दृष्टान्तः इत्येवं रीत्या अत्र एतैः दृष्टान्तैः किमुच्यते इत्युक्ते खट्वा शब्दः आकारान्त स्त्रीलिङ्गः इति निर्धारयितुं शक्यते। एवं वृक्षशब्दः आकारान्त पुल्लिङ्गं निर्धारयितुं शक्यते। वस्त्रान्तर्हितवच्चा तत् इति पुनः दृष्टान्तः। वस्त्रान्तर्हितानि द्रव्याणि इव खट्वा वृक्षयोः लिङ्गं नोपलभ्यते इति। नाम वस्त्रमेकं भवति, वस्त्रस्य अन्तः किं वस्तु स्थापितं, तस्मिन् वस्त्रे किं वस्तु वर्तते इत्यस्माभिः न ज्ञायते। तद्रीत्या खट्वा शब्देपि स्त्रीलिङ्गत्वं वर्तते, एवं वृक्षशब्देपि पुल्लिङ्गत्वं वर्तते। कुतः तत्र न भासते इत्युक्ते अत्र षड्भिः प्रकारैः भावानाम् अनुपलब्धिर्भवति इति। पदार्थानाम् अनुपलब्धिः नाम अप्रत्यक्षत्वं षड्भिः प्रकारैः भवति। कथम्? अतिसन्निकर्षात्, अत्यन्तं समीपे
कोऽपि पदार्थः यथा न ज्ञायते, यथा स्वचक्षुर्गत अंजनादेः चक्षुषि अंजनं वर्तते किन्तु तस्य प्रत्यक्षता अस्माकं नास्ति। वयं सर्वान् पदार्थान् चक्षुषा एव पश्यामः किन्तु चक्षुषि यत् अंजनम् इति वर्तते तत् अस्माभिः न द्रष्टुं शक्यते। कुतः इत्युक्ते अतिसन्निकर्षात् तत्र अंजनस्य अप्रत्यक्षता। एवम् अतिविप्रकर्षात् यथा उड्डीनस्य शकुनिः, शकुनिः नाम पक्षी, पक्षी आकाशे बहुदूरे विप्रकर्षणं दूरे बहुदूरे उड्डीनः भवति, तदानीं तत्र कः अयं पदार्थः इति सुष्ठु न द्रष्टुं शक्यते। कोऽपि पक्षी इव तत्र भवति इत्येवम् अतिविप्रकर्षात् उड्डीनः यः शकुनिः पक्षी तस्य ज्ञानं न भवति। तृतीयं मूर्त्यन्तरव्यवधानात् यथा कुड्याद्व्यवहितस्य घटादेः। एकः घटः अत्र अस्ति, स तु नोपलभ्यते। कुतः इत्युक्ते कुड्यं तत्र व्यवधानत्वेन वर्तते, अतः कुड्यादिव्यवहितस्य घटादेः दर्शनं न भवति इत्युक्ते कुतः मूर्त्यन्तरव्यवधानात् अन्यस्य पदार्थस्य व्यवधानं। कोऽसौ अन्यः पदार्थः इत्युक्ते कुड्यमत्र, अतः मूर्त्यन्तरव्यवधानात् हेतोः पदार्थानाम् अप्रत्यक्षं भवति। एवं तमसा आवृतत्वात् अंधकार आवृतस्य गर्तादेः। इदानीं वयं रात्रौ कुत्रचित् गच्छन्तः भवेम, तस्मिन् समये तत्र गर्तः कश्चन वर्तते, सितु स कुतः न दृश्यते इत्युक्ते तमसा आवृतत्वात्, न अंधकारे वयं गच्छन्तः स्मः इति हेतोः, अतः अंधकाररूपकारणात् गर्तादेः दर्शनं न भवति इति चतुर्थः अयं प्रकारः। एवम् इन्द्रियदौर्बल्यात् तीव्राद्यावृतस्य नयनादेः केषाञ्चित् इन्द्रियाणाम् अपटुत्वं भवति, तदानीं तीव्राद्यावृतस्य नयनादेः तत्र इन्द्रियदौर्बल्यात् प्रत्यक्षता न भवति। अनन्तरम् अतिप्रमादात् नाम विषयान्तरव्यासक्तचित्तत्वात्। एतत्तु अध्येतॄणां विशिष्य अध्येतॄणां तावदेव। वयं ग्रन्थं कमपि पश्यन्तः भवेम, तत्र किं भवति इत्युक्ते दृष्टिः अन्यत्र भवति चेत् विषयान्तरव्यासक्तचित्तत्वात् अत्र पङ्क्तिः न दृश्यते। कुतः न दृश्यते इत्युक्ते अत्रैव चित्तं व्यासक्तं भवति चेत् तदानीं दृश्यते। अतिप्रमादः इत्युक्ते अनवधाना, तदेव विषयान्तरव्यासक्तचित्तवत्तात् नाम समीपे विद्यमानस्यापि पदार्थस्य अप्रत्यक्षं भवति इत्येवं रीत्या पदार्थानाम् अनुपलब्धौ षड्हेतवः उक्ताः। प्राकृते खट्वावृक्षयोः लिंगं नोपलभ्यते इत्यत्र किं कारणम् इत्युक्ते इन्द्रियदौर्बल्यं हेतुः। पञ्चमं कारणमुक्तं किल, इन्द्रियदौर्बल्यतः तिमिराद्यावृतस्य नयनादेः तद्रीत्या अस्ति तत्र खट्वायां स्त्रीत्वं वर्तते, वृक्षे पुंस्त्वं वर्तते, कुतः नोपलभ्यते इत्युक्ते इन्द्रियदौर्बल्यं हेतुः। किञ्च तयोस्तु तत्कृतं दृष्ट्वा, पूर्वमुक्तं स्त्रीकृतं शब्दं दृष्ट्वा स्त्री इत्यवसीयते, पुंस्कृतं दृष्ट्वा पुमान् इत्यवसीयते। कथं खट्वा इत्यत्र टाप्रत्ययः, वृक्षान् इत्यत्र नादेश, तस्मात् च अनुपुंसि, एतद् दृष्ट्वा तत्र लिङ्गम् अस्माभिः अनुमीयते। इत्थं पूर्वोक्तैः प्रमाणैः खट्वा वृक्षादिषु लिङ्गम् अस्त्येव, नाम आकारान्त स्त्रीलिङ्गं वक्तुं शक्यते, अकारान्त वक्तुं शक्यते। अनया रीत्या खट्वा वृक्षो न सिद्ध्यतः इति तृतीयाक्षेपस्य समाधानाय भाष्यप्रामाण्येन तत्र कथंचित् लिङ्गं साधितम्। एवं स्थिति इदानीं प्रश्नः, भोः अमरकोशे तटस्त्रिषु इति वर्तते, नाम तटशब्दः पुंलिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गे च वर्तते इति। एकस्मिन् द्रव्ये विरोधात् सर्वलिङ्ग असम्भवः। लौकिकं लिङ्गं समाश्रयामश्चेत् इदानीं पुरुषः कश्चन वर्तते, तस्मिन् पुरुषे स्त्रीत्वमपि भवति नपुंसकत्वं भवति, विरुद्धमिदम्। एवं काचन स्त्री वर्तते, तस्यां स्त्रियां स्त्रीत्वमेव स्यात्,
पुंस्तन्नैव भवति, नपुंसकत्वं न भवति। एवं नपुंसके नपुंसकत्वमेव भवति, न तु पुंस्त्वं नापि स्त्रीत्वम् इति। तद्रीत्या तटशब्दः पुंलिङ्गे वा भवेत्, स्त्रीलिङ्गे वा अथवा क्लीबे वा, किन्तु त्रिषु इति वर्तते। कथमिदम् इति स्त्रीपुंससद्भावे नपुंसकं न स्यात् इति अयं स्त्रीलिङ्गशब्दः इत्युच्यते, अतः पुंलिङ्गशब्दः तर्हि नपुंसकं न स्यात्, तद्भावे नपुंसकम् इति वचनात्। तस्मात् न वैयाकरणैः शक्यं लौकिकं लिङ्गमास्थातुम् अवश्यञ्च कश्चित् स्वकृतान्तः आस्थेयः इति महाभाष्ये अयं महान् पूर्वपक्षः कृतः। वैयाकरणैः लौकिकं लिङ्गम् आस्थातुं न शक्यं, कुतः इत्युक्ते तटस्त्रीषु इत्युक्ते तत्र स्तनकेशवती इत्येवं लक्षणमित्यಲ್ಲ, तत्र आस्थातुं न शक्यते। अतः वैयाकरणानां स्वीयं किञ्चित् लिङ्गं तत्र आश्रयणीयं भवति। तस्मात् न वैयाकरणैः शक्यं लौकिकं लिङ्गम् आस्थातुम् अवश्यञ्च कश्चित् स्वकृतान्तः, कृतान्तरं सिद्धान्तः आस्थेयः। वैयाकरणानां सिद्धान्ते लिङ्गं नाम इदं भवति, अवश्यं वक्तव्यमेव। यथा पूर्वमुक्तं तटादिषु अचेतनेषु अव्याप्तिः तत्र कस्याप्यभावात्, पूर्वमुक्तं तत्र कथं स्त्रीत्वं तत्र वर्तते, कथं वा पुंस्त्वं, कथं वा क्लीबत्वं। किञ्च दारादिषु लौकिकस्त्रीत्वस्य सत्त्वेन पुंस्त्वम् अनुपपन्नं, तत्र अकारान्तः पुंलिङ्गः दारशब्दः नित्यं बहुवचनान्तः, दाराः दारां दारैः दारेभ्यः दारेभ्यः दाराणां दारेषु। अत्र स्त्रीवाचकः सः भवति, पुंलिङ्गे वर्तते, अतः लौकिकस्त्रीत्वं तत्र अस्ति इति हेतोः अकारान्तः यः शब्दः उक्तः पुंलिङ्गः इति तत्तु अनुपपन्नं, स्त्रीलिङ्गत्वमेव वक्तव्यं। किन्तु लोके कथं वर्तते, अकारान्तः पुंलिङ्गः दारशब्दः नित्यं बहुवचनान्तः इति, कथमिदम् इति। अतः वैयाकरणैः लौकिकं लिङ्गम् आस्थातुं न शक्यं, नाम तटस्त्रिषु इत्येकं कारणम्। एवं दारादयः शब्दाः पुंसि प्रयुज्यन्ते, इदं कथम्, अतः लौकिकं लिङ्गम् एतैः आश्रयितुं न शक्यते। तदानीम् उच्यते सत्यं भोः, तर्हि संस्थ्यानप्रसवो लिङ्गम् आस्थेयौ सुकृतान्ततः इति समाधानोक्तं। नाम संस्थ्यानं प्रसवः इति लिङ्गलक्षणं तत्र उच्यते। कथं स्त्या इति अस्यां गर्भः इत्यस्मिन् अर्थे स्त्यै शब्दसङ्घातयोः इति धातोः ड्रट् प्रत्ययः क्रियते औणादिकः। ऐकारस्य स्त्यै इत्यत्र ऐकारस्य टेः लोपः डित्वात्, लोपो विरलितसूत्रेण नाम स्त्यै इत्यत्र यकारस्य तत्र लोपः भवति। एवं ड्रट् टित् भवति, टित्वात् ङीपि स्त्री इति भवति, अधिकरणसाधनः। कथं स्त्या इति अस्यां गर्भः इति स्त्री इति। एवं पार्श्वे स्थापितं। पुंस् शब्दः कथं निष्पन्नः इत्युक्ते शूं प्राणिगर्भविमोचने इति धातुः, तस्मात् धातोः पुनः औणादिकः मसुन् प्रत्ययः, धात्वादेशः सः सु इति वर्तते, धातः सः सु, ऊकारस्य स्थाने ह्रस्वे उकारे सु। एतावत् किं जातं, पुमस् बाहुल नाम सकारस्य स्थाने पकारादेश, शूङ् इत्यत्र वस्तुतः धात्वादेशसहितसूत्रेण सकारः जातः, ततः परम् अनेनैव निपातनात् पकारादेशोऽपि किं जातं, तत्र पुंस् इति पुमस् इति जातं, बाहुलकात् अकारसोऽपि पुंस् इति। कोऽर्थः, सूते नाम अपत्यं जनयति इति पुमान् कर्तृसाधनः। जागृते श्रूयताम्, एतावत् स्त्री नाम स्त्या इति अस्यां गर्भः इति स्त्री, सूते नाम अपत्यं जनयति इति पुमान्। अनया रीत्या पुंस् शब्दस्य स्त्री इति शब्दस्य च व्युत्पत्तिः प्रदर्शिता। तत्र स्त्री शब्दः अधिकरणसाधनः, एवं पुंस् शब्दः कर्तृसाधनः। शास्त्रे तु शब्दद्वयमपि भावसाधनम्। संस्थ्यानं स्त्री नाम संस्थ्यानं नाम तिरोभावः, प्रवृत्तिः पुमान् आविर्भावः, संस्थ्यान प्रसवो लिङ्गम् इत्युक्ते संस्थ्यानं नाम तिरोभावः स्त्री, प्रसवः प्रवृत्तिः पुमान् नाम आविर्भावः। किञ्च सत्त्वादीनम् उपचयादीनापि लिङ्गव्यवस्था भवति। सत्त्वादीनाम् इत्युक्ते सत्त्वरजस्तमो गुणानां तिरोभावः स्त्री, सत्त्वरजस्तमो गुणानाम् आविर्भावः पुमान् नाम गुणानाम् आधिक्ये पुमान्, न्यूनतायां स्त्री, सामान्ये नपुंसकं साम्ये नपुंसकम्।
एताः अवस्थाः शब्दगोचराः तत्तत् शब्दमाश्रित्य इति वक्तुं शक्यते नाम शब्दजन्यप्रतीति विषयाः एव किञ्च प्रवृत्तिनिवृत्ति लोकव्यवहारनिमित्ते नाम कः शब्दः पुंलिङ्गे कश्च शब्दः स्त्रीलिङ्गे को वा शब्दः नपुंसकलिङ्गे इति लोकव्यवहारात् ज्ञातव्यम् इति तदेव तत्र भर्तृहरिणा उक्तं भावतत्त्वविदशिष्टाः शब्दार्थेषु व्यवस्थिताः यद्धर्मेऽङ्गतामेते लिङ्गं तत्तत्प्रचक्षते इति नाम येषां शब्दानां यल्लिङ्गम् उपादाय शिष्टाः साधुत्वावगमपूर्वकं धर्मजनकबुद्ध्या प्रयोगं कुर्वन्ति तेषां शब्दानां तदेव लिङ्गम् इति नाम शब्दाः नित्याः सिद्धे शब्दार्थसम्बन्धे नाम प्राचीनैः नाम अनादितः आरभ्य यः शब्दः यस्मिन् लिङ्गे प्रयुज्यमानः वर्तते भावतत्त्वविदशिष्टाः शब्दार्थेषु व्यवस्थिताः यद्धर्मे अंगतामेति लिंगं तत्तत् प्रचक्षते नाम अकारान्तः पुंलिङ्गः रामशब्दः इत्युच्यतेदेव धर्मः आयाति अकारान्त नपुंसकलिङ्गः दारशब्दः इत्युक्ते धर्मः नायाति एवम् अकारान्तः पुंलिङ्गः दारशब्दी इत्येव वक्तव्यं स्त्रीलिङ्गे न वक्तव्यं तदानीं तत्र धर्मः आयाति येषां शब्दानां यल्लिङ्गम् उपादाय शिष्टाः के पुनः शिष्टाः इत्युक्ते वैयाकरणाः इति उक्तम् अनया रीत्या लिङ्गज्ञानं कथं भवति इत्युक्ते तत्तत् कार्यं दृष्ट्वा नाम इदानीं यथा खट्वा इत्यत्र टा प्रत्ययं दृष्ट्वा वृक्षान् इत्यत्र लकारादेशः कार्यं दृष्ट्वा लिङ्गम् अनुमीयते किञ्च अनादितः ये शिष्टाः तास्तान् शब्दान् तत्तल्लिङ्गेषु प्रयुञ्जते तदनुसारेण परम्परया अपि अस्माकं लिङ्गज्ञानं भवति इति अनया रीत्या अस्मिन् पाठे स्त्रियाम् इति सूत्रस्य लघुव्याख्यानं कृतं लौकिकं लिङ्गलक्षणं स्तनकेशवती स्त्रीशा लोमशः पुरुषः स्मृतः इत्यादि लौकिकलिङ्गलक्षणम् उक्तं तदाश्रयेण नाम लौकिकलिङ्गस्य समाश्रयेण भृकुंसादिषु स्त्रीत्व आपत्तिः खट्वावृक्षयोः लिङ्ग अनापत्तिः इति दोषः प्रदर्शितः तद्दोषवारणय मृगदृष्टान्तः गन्धर्वनगरदृष्टान्तः आदित्यगतदृष्टान्तः वस्त्रान्धदृष्टान्तः इति तत्र चत्वारः दृष्टान्ताः उक्ताः किञ्च संस्थानप्रसो लिङ्गम् इत्यमृत्य शास्त्रीयं लिङ्गलक्षणं प्रोक्तं तथैव सत्त्वादीनाम् उपचयादिनापि लिङ्गव्यवस्था भवति इति एवं शिष्टानां प्रयोगानुसारेण च तत्तच्छब्दानां तत्तल्लिङ्गव्यवस्थां क्रियते इत्येवं रीत्या लिङ्गव्यवस्थायां कोऽपि दोषः नास्ति इति अस्य पाठस्य सारः भवति इति शम्